ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। शास्त्री द्वितीयवर्षस्य कृते अयं पाठः। निरुक्ते द्वितीयाध्याये पञ्चमपादः। पञ्चमः पादः इदानीम् अध्याप्यते। रश्मीनामानि उत्तराणि पञ्चदश। रश्मीनामानि उत्तराणि पञ्चदश। इतः प्राक् तु आदित्यो भवति, गौः आदित्यो भवति इति आसीत्। इदानीं रश्मीनामानि, आदित्य सकाशात् एव रश्मिः आगच्छति। तस्मात् उत्तराणि मन अनन्तरम्, उत्तराणि अग्रिमाणि नामानि पंचदश संख्याकानि विद्यन्ते। इसके बाद 15 नाम रश्मि के कहे गए हैं। क्यों कहे गए हैं? उत्तराणि क्यों कहा? क्योंकि इससे पहले आदित्य की चर्चा हुई और आदित्य से ही सूर्य की रश्मि आती है। तस्मात् रश्मि नामानि उत्तराणि पंचदश। इसके बाद सूर्य गो के बाद में, सूर्य के बाद में अब रश्मि की चर्चा हो रही है। 15 नाम हैं रश्मि के। कथयति रश्मि कस्मात्, कस्मात् रश्मि रश्मि भवति। रश्मि यमनात्, यमनात् अर्थात नियंत्रणात्, नियंत्रणं करोति रश्मिः। यम धातुः सकाशात् इन प्रत्ययः रश्मिः रस आदेशे उनादि प्रत्ययेन अस्य शब्दस्य सिद्धिर्भवति। तस्मात् रश्मिः। तेषाम् आदितः साधारणानि पंच अश्वरश्मिभिः। कथयति तेषाम् आदितः, केषां? पंचदश नाम्नाम् आदितः। पंचदश नामानि यानि पठितानि विद्यन्ते निघण्टौ, तत्र तेषु आदौ यानि पंचनामानि विद्यन्ते तानि पंच अश्वरश्मिभिः। अश्वरश्मिभिः अश्वस्य रसनाः, लगाम इति वक्तुं शक्यते। घोड़े का लगाम अश्वस्य रश्मिः। यथा भगवतः सूर्यस्य रश्मिः तद्वदेव अश्वस्य रश्मिः इत्यपि श्रूयते। तेषाम् आदितः साधारणानि अश्वरश्मिभिः, अर्थात यानि नामानि पंचदश संख्याकानि तत्र पठितानि विद्यन्ते तेषु तो पंचनामानि आदितः यानि पठितानि विद्यन्ते तानि सर्वाणि अश्व रसना वाचकानि विद्यन्ते। अश्वस्य रसना लगाम इत्यस्य वाचकः, घोड़े का लगाम तस्य वाचकः। अन्यानि नामानि अवशिष्टानि 10 नामानि सूर्य रश्मीनां कृते विद्यते। दिङ्नामानि उत्तराणि अष्टौ। पुनः उत्तराणि, उत्तराणि का मतलब इसके बाद। कथम? आदौ रश्मिः, यावत् रश्मिः प्रकाशः न भवति तावत् तो दिग्ज्ञानं कर्तुं न शक्यते। रात्रौ यदि चेत् आकाशेऽपि तारकादयः न भवन्ति तर्हि दिक् नियन्त्रणं, दिङ् नियमः, यत्र भवान् वसति तत्र स्मृति मात्रेणैव तत्र दिग्ज्ञानं क्रियते। परन्तु मार्गे अपरिचिते स्थले
यदि चेत रात्रौ तारकादयः न विद्यन्ते न च रश्मिः अस्ति भगवतः सूर्यस्य तर्हि कथं तो दिग्ज्ञानं स्यात्। तस्मात् दिङ्नामानि यदि चेत् किरणाः विद्यन्ते सूर्यस्य रश्मयः विद्यन्ते तदा तो दिग्ज्ञानं कर्तुं तस्मात् दिङ्नामानि उत्तराणि अष्टौ दिङ्नामानि विद्यन्ते। कथं दिशः कस्मात् दिशते आसादनात् अपि वा अभ्यसनात्। आसादनात् दिशते निर्देशनार्थक दिश धातुः सकाशात् दिशा इति शब्दस्य सिद्धिर्भवति। आसादनात् पदार्थानाम् आसन्नम् उपस्थापनं तत्र क्रियते अथवा सर्वव्यापकत्वात् दिक् इति शब्देन उच्यते। तत्र काष्ठा इति एतत् अनेकस्यापि सत्त्वस्य नाम भवति। कहते हैं वहाँ तत्र कुत्र इदानीं कस्य प्रसंगः प्रचलति। प्रसंगः वर्तते दिङ् नामानि उत्तराणि अष्टौ। तत्र तो नामसु एकं नाम वर्तते काष्ठा। दिशस्तु ककुभः काष्ठा अमरकोशेऽपि प्रसिद्धः। तो काष्ठा इति एतस्य अनेकस्यापि सत्त्वस्य नाम भवति। अयं शब्दः काष्ठा शब्दः दिग्वाचकः अस्ति, परन्तु अस्य शब्दस्य अनेके अर्थाः कल्पिताः शास्त्रादौ दृश्यन्ते। शास्त्रेषु अनेके अर्थाः विद्यन्ते। तस्मात् काष्ठा भवति सत्त्वस्य मनद्रव्यस्य लिंगसंख्यान्वितं द्रव्यं सत्त्वमित्यभिधीयते। अनेक सत्व में अनेक नाम द्रव्य में यह काष्ठा नाम सुना जाता है, अर्थात अनेक वस्तुओं के नाम काष्ठा है। यथा काष्ठादिशो भवन्ति क्रांत्वा स्थिता भवन्ति। काष्ठा दिशः दिशस्तु ककुभः काष्ठा। तो दिशः 10 संख्या का दिशः विद्यन्ते तस्मात् क्रांत्वा स्थिता भवन्ति। क्रांत्वा स्थित्वा स्थिता भवन्ति। पुनश्च काष्ठा उपदिशो भवन्ति। चतस्रः प्रमुखः दिशः विद्यन्ते। प्राची दक्षिणा प्रतीचि उदीचि। पुनश्च उपदिशः तो आग्नेय नैऋत्य वायव्य ईशान इति उपदिशः भवन्ति। इतरेतरं क्रांत्वा स्थिता भवन्ति। तो दिशोर मध्ये उपदिशा दिशाओं के मध्य में। तत्र यथा आग्नेय कोणस्य स्थितिः उपदिशः ज्ञानं क्रियते कथं स्यात्। तत्र अग्निः कथं भवति, अग्निकोणस्य स्थितिः कथं जायते। यद् पूर्वस्य तथा च याम्यदिशायाः दिशः याम्यस्य च दक्षिणस्य च यत्र सम्मेलन संयोगः भवति पूर्व दक्षिणयोर संयोगः तो आग्नेय कोण इति उच्यते। तद्वदेव दक्षिण पश्चिमयोः संयोगः तो नैऋत्य भवति। पश्चिम उत्तरयोः संयोगः वायव्य भवति। उत्तर पूर्वयोः संयोगः तो ईशान भवति। तो क्रांत इतरेतरं क्रांत्वा स्थिता भवन्ति। उपदिशः क्रांत्वा अर्थात द्वयोः स्थानं तो गृहीत्वा स्थिता भवन्ति इति उच्यते। उपदिशः आदित्योऽपि काष्ठा इत्युच्यते। आदित्यः अपि काष्ठापदेन उक्तो भवति। क्रांत्वा स्थितो भवति। क्रांत्वा मन स्थित्वा गृहीत्वा स्थानं गृहीत्वा तत्र स्थितो भवति। तस्मात् तु काष्ठा शब्देन उच्यते सूर्यः। आज्यन्तोऽपि काष्ठोच्यते क्रांत्वा स्थितो भवति। आज्यन्तः इत्युक्ते किं, युद्धभूमिः समरः। तत्रापि काष्ठापदेन उच्यते
क्रांत्वा तत्र युद्धाय दूरतः समागताः सैनिकाः स्थिताः भवन्ति। तत्र आपोपि काष्ठा उच्यन्ते। आपः माने जलानि, तान्यपि काष्ठा उच्यन्ते। कथं? तो क्रांत्वा स्थिता भवन्ति। क्रांत्वा अर्थात यानि जलानि सरसि भवन्ति तानि क्रांत्वा स्थिता भवन्ति। स्थावराणां जलानां कृते एष पर्यायः अत्र प्रदत्तः। अर्थात जलम एकं जलं प्लवहति, अपरं च तो कूपादौ स्थिरं भवति। क्रांत्वा स्थिता भवन्ति इति आपोपि काष्ठा उच्यन्ते क्रांत्वा स्थिता भवन्ति इति। आप शब्दः नित्य बहुवचनान्तः तथा च स्त्रीलिंगे प्रसिद्धः। आप शब्द नित्य बहुवचनांत है और यह स्त्रीलिंग में प्रसिद्ध है। तस्मात् स्थावरस्य जलस्य कृते काष्ठा शब्दस्य व्यवहारः दृश्यते। क्रांत्वा स्थिता भवन्ति। तत्रैव एकम् उदाहरणं मन्त्रमाध्यमेन प्रदत्तम्। अतिष्ठन्तीनाम् अनिवेशनानां काष्ठानां मध्ये निहितं शरीरं वृत्रस्य निन्यं विचरन्त्यापो दीर्घं तम आशयदिन्द्रशत्रुः। अतिष्ठन्तीनाम् अनिवेशनानां काष्ठानां मध्ये निहितं शरीरं वृत्रस्य निन्यं विचरन्त्यापो दीर्घं तम आशयदिन्द्रशत्रुः। अत्र अपां विशेषणभूतानि पदानि विद्यन्ते। अतिष्ठन्तीनाम् अनिवेशनानाम्। अतिष्ठन्तीनां किं? तो यानि जलानि न तिष्ठन्ति। अतिष्ठन्तीनाम् इत्यस्य व्याख्यानावसरे भगवान् यास्काचार्यः ब्रूते अतिष्ठन्तीनाम् अनिविशमानानाम् इति अस्थावराणां काष्ठानां मध्ये निहितं शरीरं मेघः। अतिष्ठन्तीनां कदापि यस्य जलस्य गतिः अवरुद्धा न भवति तत् न तिष्ठन्ति। अतिष्ठन्तीनाम् अनिविशमानानां यस्य विश्रामः न दृश्यते। यः कदा सदा सर्वदा प्रस्यन्दमानानां जलानां कृते तो काष्ठानां मध्ये निहितं शरीरं। तो काष्ठानां मध्ये जलानां जलस्य पर्यायभूतः काष्ठ शब्दः। काष्ठानां जलानां मध्ये शरीरं कस्य शरीरं? तो मेघस्य शरीरं। मध्ये निहितं शरीरं। निहितं स्थापितं शरीरं वर्तते। निहितं शरीरं स्थितं शरीरम् आपवृत्तस्य निन्यं विचरन्त्यापः। आपः वृत्रस्य निन्यम्। आपः जदा जलं वृत्रस्य मेघस्य। वृत्रस्य मेघस्य शरीरं निन्यं निम्न प्रदेशे विचरन्ति। विचरणं करोति, धृत्वा करोति। तदा इंद्रशत्रुः। इंद्रः यस्य शत्रुः वर्तते। मेघः इंद्रः यस्य कस्य शत्रुः इंद्रः वर्तते? तो वृत्रस्य। वृत्र अत्र मेघनामना परिचितो भवति। मेघः वृत्रः। तत्र मेघमध्ये जलानि भवन्ति। जल सर्वदा मेघः प्रचलति एव। मेघस्य सदा सर्वदा गतिः दृश्यते। दीर्घं तमः तस्मिन् काले यदा तो मेघाच्छन्नम् आकाशः भवति। मेघेन आच्छादितः आकाशः दृश्यते। तस्मिन् काले किं? तद्दीर्घं तमः आशयत् इन्द्रशत्रुः। दीर्घं तमः अत्र तो महान्धकारः गाढान्धकारः संसारे जायते। सर्वत्र अन्धकारस्य प्रस्तावः भवति। तस्मात्
अतिष्ठन्तीनाम् अनिविश्यमानानाम् इत्यावस्थावराणां काष्ठानां स्थावरः नास्ति। यानि जलानि प्रवहन्ति तानि अस्थावराणां गतिः। काष्ठानां मध्ये निहितं शरीरं मेघः। काष्ठानां मध्ये मेघा, जलानां मध्ये तस्य वृत्रस्य शरीरं मेघः। शरीरं मेघः। शरीरं कस्मात्? कथं शरीर शब्दस्य किं निर्वचनं स्यात्? तशरीरं शृणाति शमनातिर्वा। श्रीहिंसायां तस्य हिंसा भवति, तस्य क्षरणं जायते। शमो अपशमे उपशमे शमनातिर्वा। वृत्रस्य निर्माणं वृत्रस्य निर्माणकार्यं तत्रैव जायते। विचरन्ति बीजानन्त्यापः, अर्थात जलम आपः बीजानन्ति। दीर्घं द्राघतेः, अर्थात दीर्घम इत्युक्ते किं? द्राघतेः, दीर्घ माने दूरतरं भवति। तमस्तनोतेः, तमः अर्थात तमो तनु विस्तारे इत्यस्मात् धातु तम शब्दस्य निष्पत्तिर्भवति। आशयत् आशेतेः, आशेतेः अतः उपवेशनम्। इंद्रशत्रुः, इंद्रः अस्य शमयिता वा शातयिता वा, तस्मात् इंद्रशत्रुः। इंद्रः अस्य शमयिता वा शातयिता वा, तस्मात् इंद्रशत्रुः। इंद्रः एव, भगवान् इंद्रः अस्य मेघस्य वृत्रस्य तथा कथितस्य असुरस्य राक्षसस्य संहारकः शातयिता वा विद्यते। तस्मात् इंद्रशत्रुः पदेन, तस्मात् इंद्रशत्रुः इति उच्यते। इंद्रः शत्रुः यस्य। इंद्रशत्रुः शमयिता अर्थात शमनं करोति। इंद्रशत्रुपदे कृन् प्रत्यय शम इति। शातयिता वा इंद्रः तस्य छेदनं करोति। बहुप्रयासेन वृष्टिकर्म कारयति करोति च। इदानीं प्रश्नः भवति, यत् इन्द्रवृत्रयोर्मध्ये कलहः युद्धं पुराणादौ सर्वत्र ख्यापितं वर्तते। कोऽयं वृत्रः, किमस्ति वैशिष्ट्यं? वृत्रासुरस्य वधः पुराणादौ बहुधा गीतः। तस्मात् तद्को वृत्रः। तो मेघ इति नैरुक्ताः, निरुक्तस्य सिद्धान्ते मेघ पदवाच्यः एव इति। मेघः एव वृत्रः भवति। त्वष्ट्रोऽसुर इत्यैतिहासिकाः ऐतिहासिकाः वदन्ति अयम् एकः असुरविशेषः विद्यते। परन्तु किञ्चित् वैज्ञानिकं तत्त्वम् अत्र आदाय प्रस्तौति भगवान् यास्काचार्यः। यत् अपां च ज्योतिषश्च मिश्रीभावकर्मणो वर्षकर्म जायते तत्रोपमार्थेन युद्धमर्वर्णा भवन्ति। किं भवति? अपां च ज्योतिषां च, अपां च ज्योतिषां च, जल और विद्युत प्रकाश, जल और विद्युत, ज्योतिषां ज्योतिषश्च मिश्रीभावकर्मणः तयोः सम्मेलनेन, यदा जल ज्योतिषश्च ज्योतिषयोः सम्मेलनं भवति, संघर्षः भवति, क्रियाविशेषः क्रियते। अपां च ज्योतिषश्च मिश्रीभावकर्मणः, यदा तयोः आत्मसम्मेलनं भवति तत्र काचित् प्रतिक्रिया जायते। तत्र ध्वनिः भवति, मेघस्य गर्जना भवति, तत्रैव वर्षकर्म जायते। एषा क्रिया, एषा प्रतिक्रिया तो वृष्टिकर्मणि भवति। वर्षकर्मणि तत्र उपमार्थेन, तत्रैव तो इमाम् आख्यायिकाम् आदाय ऋषयः विषयस्य गाम्भीर्यं दृष्ट्वा किं कुर्वन्ति ऋषयः? यत् सारल्येन, सहजेन, सामान्येन व्यापारेण यथा
विषयस्य गूढ़रहस्यस्य ज्ञानं जायेत यथा ज्ञानं भवेत् तथा कुर्वन्ति। ऋषयः रहस्यगतानां पदार्थानां रहस्य उद्घाटनाय रहस्य प्रबोधनाय सारल्येन कथानकमाध्यमेन तो तत्र चेतना चेतन विभागेन वा तो कार्यं कुर्वन्ति। तस्मात् युद्धवर्णा इति दृश्यन्ते। तत्र श्रूयते यत् वृत्र इन्द्रयोर्मध्ये युद्धं जातं। तस्मात् यद्यपि इन्द्रः अन्तरिक्षस्थानीयः अयं मेघः अपि तत्रैव वर्तते, तो इन्द्रवृत्रयोर्मध्ये वृत्रः मेघगतः जलधरः वर्तते, जलं धार तत्र तस्य मेघस्य यथा बृहदाकारं शरीरं प्रोक्तं, परन्तु तस्य जलस्य क्षरणं पृथिव्यां कथं भवेत् एतत् कार्यं भगवान् इन्द्रः वायवीय शरीरधरः स एव करोति। तस्यैव कार्यम् इदं वर्तते। पुनः अहिवत्तु खलु मंत्रवर्णा ब्राह्मणवादाश्च। अहिवत्तु खलु पुनः निश्चित रूपेण केचन मंत्रवर्णाः मंत्राः सन्ति। ब्राह्मणग्रन्थेषु च अयं प्रसंगः प्राप्यते। मंत्रेषु तथा च ब्राह्मणग्रन्थेषु वृत्र इन्द्रवृत्रयोर्संवादः, इन्द्रवृत्रयोः युद्धम्, इन्द्रवृत्रयोः कलहः बहुधा वर्णितः वर्तते, युद्धं वर्णितं वर्तते। तत्र विवृद्ध्या शरीरस्य स्रोतांसि निवारयाञ्चकार तस्मिन् हते प्रशस्यन्दिर आपः। किं भवति? तो शरीरस्य विवृद्ध्या अस्य वृत्रस्य मेघस्य शरीरं बृहदाकारं भवति, सर्वत्र व्याप्तं भवति। तत्र जलानि निगूढानि निहितानि विद्यन्ते। अत्र पृथिव्यां कृषकाः, पादपः, जीवाः, भूतानि, प्राणिनः जलानि वाञ्छन्ति। तत्कृते भगवान् इन्द्रः मेघस्य शरीरं विदार्य विस्तृतं शरीरं खण्डं खण्डं कृत्वा पुनश्च जलानां प्रवहनं करोति कारयति च। तस्मिन् हते यदा मेघस्य अर्थात् तथा कथितस्य तथा रूपस्य वृत्रस्य असुरस्य संहारः भवति तदा जलानि प्लवहन्ति, स्रोतांसि जलानि प्लवहन्ति। निवारयाञ्चकार स खलु वृत्रः जलानाम् अवरोधनं कृत्वा मेघमध्ये भवति। तस्य वधः एव अनेन प्रकारेण अनेन प्रसंगेन प्रकीर्तितः। पुनः द्वितीयः मंत्रः वर्तते। कहता है जो दास पत्नी रहि गोपा अतिष्ठन् निरुद्धा आपः पणिनेव गावः अपां बिलमपि हितं यदासीद् वृत्रं जघन्वा अपतद्बवार। दास पत्नी रहि गोपा अतिष्ठन् निरुद्धा आपः पणिनेव गावः अपां बिलमपि हितं यदासीद् वृत्रं जघन्वा अपतद्बवार। दास पत्नी, दासः द्विधा दासः संस्कृत साहित्ये प्रचलति। एकः दासः दास्री दानी धातुः, तो उत्कल ब्राह्मणानां सरणिं भवति दासः। तत्र तालव्य शकारमद् युक्तः दासः अर्थात् दानकर्मास दासः। अपरः दासः दसु उपसमे दसु धातु वर्तते। दासः उपक्षयार्थकः दसु धातुः। तस्मात् जो हि दास कर्म करोति, जो हि सेवां करोति, वृत्तिं प्राप्य सेवाम् असौ दासः। दासपत्नी अहिगोपाः यथा अहिगोपाः, अहि माने अत्र अहि शब्दः मेघवाचकः।
सुरक्षितः दासपत्नी अहि जलम पानिना यथा जलम दासपत्नी अहि गोपा अतिष्ठन् निरुद्धा आपः पनिनेव गावः। दासपत्नी दासस्य रक्षकः, दासस्य पत्नी पारक्षण इत्यस्मात् धातोः सकाशात् पत्नी शब्दः किं भवति? पातिर्रति। पुनश्च एकं सूत्रं वर्तते, तो पत्युर्णो यज्ञ संयोगे, पत्युर्णो यज्ञ संयोगे अनेन नकारः आगच्छति। पुनश्च ऋण्येभ्यो गीप्, ऋदन्तेभ्यो नान्तेभ्यश्च गीप् स्यात् इत्यनेन सूत्रेण गीप् भवति, तेन पत्नी शब्दस्य निष्पत्तिर्जायते। तो दासपत्नी मेघस्य संरक्षणं कृतवान् तद्वदेव यथा तो पनिनेव गावः। पनिः सर्मापनि संवादः ऋग्वेदे प्रसिद्धः। सर्मापनि संवादः। तो पनिः असुरः किं कृतवान्? देवानां गां हृत्वा तत्र पर्वतानां मध्ये उपत्यकायां स्थापयामास। तत्र गवां गोपन विधिं ज्ञातुं तो शर्मा नाम्नीं सुनीं देवाः प्रेषयामासुः। तत्रैव शर्मापनिः तथा यथा पनिनेव गावः। तेषां गवां ज्ञानं केषाञ्चिदपि पार्श्वे नासीत्। न कोऽपि जानाति स्म कुत्र इमाः वा इमे गावः विद्यन्ते, कुत्र संरक्षिताः सन्ति, केन अपहृताः एते गावः। अपां बिलम् अति तद्वदेव यथा तत्र गावः उपत्यकायां पर्वतस्य उपत्यकायां संरक्षिताः आसन्, तद्वदेव जलम् अपि मेघमध्ये जलम् अपि संरक्षितम् आसीत्। अपां बिलं पुनश्च अपां बिलम् अपिहितं जलाशे वित्रं जघन्न। अपां अर्थात यत् जलस्य तो केन्द्रम् आसीत्। बिलं किं भवति? यत्र किञ्चित् स्थातुं शक्यते। अपां बिलम् अर्थात जलानां स्थानम्। अपिहितं जला वृत्रं जघन्वा अपतद्बवार। तत्र वृत्र नामकः असुरः माने मेघः, अर्थात वृत्रः अर्थात जलमय शरीरधरः कश्चित् अत्र वक्तुं शक्यते। तो वृत्रं जघन्वान्, वृत्रं हत्वा पुनः जलस्य प्रवर्षणं चकार। वृत्रं तेन तो किं जातं? यदा वृत्रस्य वधो भवति तदा जलस्य द्वारं स्वयमेव उद्घाटितं जायते। शनैः शनैः तो तद्वर्षणं वर्षकर्म जातुं सिद्धं। तस्यैव मन्त्रस्य तो यास्काचार्येण व्याख्यानं कृतं। दासपत्नी दासाधिपत्न्यः, दासपत्नी दासाधिपत्न्यः, दासानां संरक्षकः। दासो दस्यते उपदासयति कर्माणि। दासः दसोपक्षये इत्यस्मात् धातोः सकाशात् निष्पन्नोऽयं शब्दः कर्माणि कार्याणां कर्ता वर्तते, कार्यं समापयति। तस्मात् उपदासयति कर्माणि, कर्माणि सम्पादयति। अहि गोपा अतिष्ठन् अहिना गुप्ताः, मेघेन गुप्ताः संरक्षिताः गुपुरक्षणे। अहि अयनात् एति अंतरिक्षे, अहि मेघः अंतरिक्षे एति गच्छति चलति। अयमपि इतरो अहि एतस्मादेव। एकः अहि अस्माकं समाजे अस्माकं ग्रामे। नमोस्तु सर्पेभ्यो जे के च पृथिवी मनो जे अंतरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः। सर्पवाच्यः अहि शब्दः, अहि सर्पस्य पर्यायभूतः अहि। तो अयम अहि एतस्मादेव। निर्हर्षितो विसर्ग आहन्ति इति। निर्हर्षितो विसर्गः इत्युक्ते किम्?
अत्र आ इति उपसर्ग पूर्वकात् तो अहि शब्द मेघवाचक अहि शब्द इन गतो आ इति कि आ उपसर्ग पुरहन धातु सकाशात् तो अहि शब्द तथा निष्पन्न किं भवति तो निर्हर्षितोपसर्गः किम् आ इत्यस्य ह्रस्व भवति। तो प्रक्रिया दशायां तत्र शब्दस्य स्वरूपं दृष्ट्वा यथा किं निर्मातव्यं भवति अकिं निर्मीयते। कदाचित् प्रक्रियायाः ज्ञानाभावे यथा तो रचयामास वानरम् इति श्रूयते। विनायकं प्रकुर्वाणः रचयामास वानरम्, बनाना कुछ था बन गया कुछ। तो ये कहते हैं तद्वत् अहि अयनात् एति निर्हर्षितो विसर्गः। तो इदानीम् अभीष्टः शब्दः वर्तते अहि, उपसर्गः वर्तते आङ् आ इति, परन्तु शब्दः वर्तते अहि हन धातुः इन प्रत्ययः। इन प्रत्यय उणादि मध्ये अस्य सिद्धिर्भवति। तर्हि कथं स्यात् आ इत्यस्य ह्रस्वाकार निर्हर्षितो विसर्ग आहन्ति इति किं करोति तो विषेण भक्षणेन संहारयति जनान् इतरान् सर्वान् दंशमाध्यमेन निरुद्धा आपः पणिनेव गावः। यथा पणिः गावः पणिनेव गावः आपः तत्र निरुद्धाः तेन संरक्षिताः आसन्। पणिः वणिक् भवति। पणिः किं भवति तो वणिक् भवति, व्यापार कर्मणि रतो भवति। पणिः पणनात्, पणिः पण व्यवहार इत्यस्मात् धातोः पणिः पणनात् व्यवहार सर्वदा व्यवहारम् एव करोति व्यवहरति। वणिक् पण्यं नेनेक्ति। तो वणिक् इत्यस्य पणिः इत्यस्य तो शब्दस्य वणिक् जातः। तो वणिक् किं करोति पण्यं नेनेक्ति। पण्यं माने विक्रियमाणं यद् द्रव्यं भवति तो नेनेक्ति माने निजे शौचे सर्वदा शोधयति। अर्थात जो वणिक होता है वह जो बेचने वाला सामान है जिसका विक्रय करना है उसको हमेशा चमकाता रहता है, उसे शोधित करता रहता है, उसे पवित्र करता रहता है। वणिक पण्यम नेनेक्ति। अपाम बिलम अपिहितम इदासीत। अपाम बिलम अर्थात जलस्य बिलम, जलानाम बिलम, स्थानम अपिहितम आच्छादितम इदासीत। तो बिलम किंतु बिलम भरम भवति विभर्ते। बिलम भरम भरम भवति तत्र स्थानम भवति रिक्तम भवति तत्र स्थान द्रव्याणां स्थापनं कर्तुं शक्यते, वहाँ कुछ रख सकते हैं, वह बिल। वृत्रम जघन्वान जघनिवान अपपबार तत्। यदा वृत्रस्य वधो जातः तदा अपाम वृष्टिः श्रूयते। वृत्रो वृणोतिर्वा वर्ततेर्वा वर्धतेर्वा। वृत्र शब्दः कथं भवति वृणोति वृंग वर्णे धातु इत्यस्मात् धातुः सकाशात् वृत्रः। वर्तते जो ही स्थानं गृह्णाति, जो वर्धते जो सद्य एव वृद्धिं प्राप्नोति। मेघस्य चरित्रं दृष्ट्वा अत्र वक्तुं शक्यते। यत् अवृणोत् तद्व्रतस्य वृत्तत्वम्। यत् अवृणोत् यत् अभवत् तद्व्रतस्य वृत्रत्वम् इति विज्ञाति ब्राह्मणे निर्वचनं क्वचित् प्रसिद्धम्। यत् अवर्तत यत् स्थानं गृहीतवान् तद्व्रतस्य वृत्तत्वम् इति विज्ञायते। यत् अवर्धत तद्व्रतस्य वृत्तत्वम् इति विज्ञायते। अत्र त्रीणि निर्वचनानि वृत्रशब्दस्य यास्काचार्येण प्रदत्तानि। किं च वृत्रो वृणास्तेः वृ आच्छादने इत्यस्मात् धातोः त प्रत्यये सति तो वृत्त शब्दः भवति। वर्तते तो वर्तते वृतु वर्तने इत्यस्मात् धातुः। यदा जलस्य तो वृष्टिर्भवति वृतु इति अक्ता प्रत्ययः। वर्धते वृद्ध्यर्थकः वृद्ध धातुः सकाशात् यतो हि वृष्टिर्भवति वर्धते एव। अनेन प्रकारेण तो वृत्र शब्दस्य व्याख्यानं संपन्नम। ये कह रहा है जो ये क्या हुआ था। दास पत्नी अहिगोपा अधिष्ठान
निरुद्धा आपः पनिनेव गावः। कहते हैं ये क्या करते हैं, तो जो दासों के रक्षक वो कहते हैं जो कार्य को दास क्यों कहलाता है, कहते दास का काम है काम को समाप्त करना, कार्य संपन्न कर देना। तस्मात् दासः दास पत्नी अहि गोपा अधिष्ठन। अहि माने हुआ मेघ, अहि मेघ का पर्यायवाची है। मेघ में जो जल छुपा है उसको जल छुप अतिष्ठन निरुद्धा आपः, जो जल कहीं भी ठहरने वाला नहीं है, जो जल उसमें प्रतिबंधित है, संरक्षित है, उसमें ढका हुआ है। कहते कैसे ढका हुआ है, तो कहते पनिनेव गावः। पनि ने क्या किया था, तो पनि नाम का असुर था, उसने इंद्रादि देवताओं के गायों को चुरा करके और पर्वत की श्रृंखलाओं में जाकर को उपत्यकाओं में जाकर के चारों तरफ से पर्वत है उस मध्य में गाय को स्थापित कर दिया था। अब उसे पता लगाने के लिए बहुत दिनों तक गाय के बारे में पता नहीं चली। फिर उसे पता लगाने के लिए शर्मा नाम की एक कुतिया उसे भेजा गया। देवसुनी उसको कहा गया है ऋग्वेद में। और वो गई है, वहाँ पर में पनि के साथ संवाद होता है। पनि उसे बहुत लोभ देता है, जो वहाँ देवता लोग तुम्हें क्या देंगे, क्या प्राप्त होगा, तुम हमारे साथ मिल जाओ। पनि ने देख लिया, अब पनि उसके लोभ प्रपंच में नहीं फंस करके वापस आती है। कहते जिस तरह से पनि ने गायों को संरक्षित कर रखा था, वैसे ही ये वृत्र अर्थात मेघ में जल सुरक्षित रहता है, जिसको कोई देख नहीं पाता है। अत्र जनानि विद्यन्ते न वा विद्यन्ते, हम दिखा में अनुमान करते हैं ये मेघ है, इसमें पानी होगा। अपाम बिलम अपिहितम, अब वह जल का जो बिल है, बिल का कहते बिलम भरम भवती। कहते बिल क्या है, तो बिल के बारे में कहते हैं बिलम भरम भवती, बिलम भरम भवती विभरते है। वह विभरते भी उपसर्ग डुभ्री धातु से बना है। बिलम भरम भर भर होता है, उसमें कुछ भर सकते हैं, उसमें स्थान, उसमें जल भर सकते हैं। तो बिल में खास करके जल भरा जाता है। वृत्रम जघनिवान, कहता वृत्र का वध कर दिया गया, उस मेघ को तोड़ दिया गया, उस आवरण को हटा दिया गया और फिर जल से जल की वर्षा होने लगी। इसके बारे में कहता है इस तरह से जो वृत्र आकाश को आच्छादित कर लेता है, जो उसे वृत्र कहते हैं, जो मारे जाने पर नीचे आने के लिए प्रवृत्त कर देता है, वह वृत्र है। और जो बरसात में बढ़ जाता है, वह वृत्र का वृत्रत्व कहलाता है। वृष्टिकाल अर्थात यदा वृष्टिकाल समागच्छति तदा मेघस्य वृद्धि स्वतः एव श्रूयते। अनेन प्रकारेण द्वितीयाध्यायस्य तो पंचमः पादः संपूर्णः, द्वितीय अध्याय का 5वां पाद पूर्ण हो गया। ओम नमः संभवाय च मयो भवाय च, नमः शंकराय च मयस्कराय च, नमः शिवाय च शिवतराय च।